श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्यघनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च। आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते। बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तुते। देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते। दुष्टरोगान् हन हन रामदूत नमोऽस्तुते। उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा। संजीव पर्वतोद्धार मम दुःखं निवारय। घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेश महोत्साह सर्वशोकविनाशक। शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टकम् यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्यघनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात्
वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेशमहोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर श्रीगणेशाष्टक यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजां
विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर श्रीगणेशाष्टक यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः यतो वह्नि भानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजाम् विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक
शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टक। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रिसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च। आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते। बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते। देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते। दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते। उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजाम् विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा। सञ्जीव पर्वतोद्धार मम दुःखं निवारय। घोरानुपद्रवान् सर्वान् नाशयाक्षासुरान्तक। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेश महोत्साह सर्वशोकविनाशक। शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टक। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः
सदा तं गणेशं नमामो भजामः। यतो वह्नि भानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष्य रक्ष्य परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च। आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजाम् विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्षासुरान्तक। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टक। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्गा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः।
यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः संपदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रिसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्यघनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष्य रक्ष्य परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्षासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर श्रीगणेशाष्टक यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः यतो वह्नि भानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रिसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव
धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च। आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते। बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते। देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते। दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते। उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा। सञ्जीव पर्वतोद्धार मम दुःखं निवारय। घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेशमहोत्साह सर्वशोकविनाशक। शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टकम्। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रिसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प
निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्यघनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च। आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते। बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते। देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते। दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते। उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा। सञ्जीव पर्वतोद्धार मम दुःखं निवारय। घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेशमहोत्साह सर्वशोकविनाशक। शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टक। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्नि भानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्यघनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च।
आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते। बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते। देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते। दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते। उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजाम्। विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा। सञ्जीव पर्वतोद्धार मम दुःखं निवारय। घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेशमहोत्साह सर्वशोकविनाशक। शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टक। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति। यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता। तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः। यतः स्थावरा जङ्गमा वृक्षसङ्घा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणः श्वापदाश्च। यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः। यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः। यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। अक्षादिराक्षसहरं दशकण्ठदर्प निर्मूलनं रघुवराङ्घ्रिसरोजभक्तं। सीताविषह्य घनदुःखनिवारकं तं वायोः सुतं गिलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपातेः मां रक्ष रक्ष परितो रिपदुःखपुञ्जात्। वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च। आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते। बन्धकं छेदया भुक्तं कपिवर्य नमोऽस्तु ते। देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते। दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते। उच्चाटयरिपून् सर्वान् मोहनं कुरु भूभुजाम्। विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मक सर्वदा। सञ्जीव पर्वतोद्धार मम दुःखं निवारय।
घोरानुपद्रवान् सर्वान्नाशयाक्षासुरान्तकम्। एवं स्तुत्वा हनुमन्तं नरः श्रद्धासमन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेशमहोत्साहः सर्वशोकविनाशकः। शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर। श्रीगणेशाष्टकम्। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ति यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेत तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसंगा मनुष्यः सदा तं गणेशं नमामो भजामः। यतो वह्नि भानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसंघा तदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसंघा यतश्चारणा वारणः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षुः यतः सम्पदो भक्तसन्तोषिकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रीसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽति कुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः।